श्रीगणेशाय नमः। अथ श्री गंगा कवच विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मंदाकिनी तथा पंचाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरण मात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नान फलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक
नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगंगा लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुर्ऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवीनामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मंदाकिनी तथा पंचाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरण मात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नान फलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं
स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगंगा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरण मात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नान फलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह
गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीगंगा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम
द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मंदाकिनी तथा पंचाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्य संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणि संयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत
जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगङ्गा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्रीगङ्गा कवचं विनियोगः। ॐ अस्य श्रीगङ्गाकवचस्य विष्णुरऋषिः विराट् छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवीनामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गङ्गायै नमः। अथ श्रीगङ्गा स्तोत्रम्। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार
मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गङ्गायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगङ्गा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्री गङ्गा कवचं विनियोगः। ॐ अस्य श्री गङ्गा कवचस्य विष्णुरऋषिः विराट् छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवीनामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गङ्गायै नमः। अथ श्री गङ्गा स्तोत्रम्। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां
रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गङ्गायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीगङ्गा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्रीगङ्गा कवचं विनियोगः। ॐ अस्य श्रीगङ्गाकवचस्य विष्णुरऋषिः विराट् छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गङ्गा त्रिपथगामिनी
मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः
त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगंगा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवीनामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गंगा स्मरण मात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नान फलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनि शुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्य संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणि संयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां
भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शंखचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्री गंगा लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी। पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा। अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मंदाकिनी तथा। पंचाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत्। गंगा स्मरण मात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गंगा स्नान फलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गंगायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं
मालती माल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गंगायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगंगा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्री गंगा कवचं विनियोगः। ओम अस्य श्री गंगा कवचस्य विष्णुरऋषिः विराट छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ओम द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मन्दाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मन्दाकिनी तथा पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि
रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गङ्गायै नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्त्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गङ्गायै नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता
न त्वत्समोत्थापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगङ्गा लक्ष्मीनारायण देवार्पणमस्तु। अथ श्रीगङ्गा कवचं विनियोगः। ॐ अस्य श्रीगङ्गाकवचस्य विष्णुरऋषिः विराट् छन्दः चतुर्दश पुरुष उद्धारण अर्थे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी विष्णुपादप्रसूतासि वैष्णवी नामधारिणी पाहि मां सर्वतो रक्षेत् गंगा त्रिपथगामिनी मंदाकिनी सदा पातु देहान्ते स्वर्गवल्लभा अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति भोगवती च पाताले स्वर्गे मंदाकिनी तथा पंचाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुरविणी जनयेत् पुत्रं वन्ध्या पुत्रवती भवेत् गङ्गास्मरणमात्रेण निष्पापो जायते नरः यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत् स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत् यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह गङ्गायै नमः। अथ श्रीगङ्गा स्तोत्रम्। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाहारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्य संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणि संयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं गङ्गायै नमः। अथ श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ
श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीगङ्गा लक्ष्मीनारायण देवार्पणमस्तु।